अथ श्रीचन्द्राष्टोत्तरशशनामस्तोत्रम् श्रीमान् शशधरश्चन्द्रोताराधीशो निशाकरः सुधानिधिस्साराध्य सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषाम् पतिः दोषाकरो दुष्टदूरः पुष्टिमांसिष्ठपालकः अष्टमूर्तिप्रियोऽनन्तकष्टदारुकुठारकः स्वप्रकाशप्रकाशात्माद्युचरो देवभोजनः कणाधरः कामभेतुःकामकृत्कामदायकः मृत्युसंहारको मत्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयबुद्धिसमन्वितः जयवातृकस्य श्रीशुभ्रो जयी जयफलप्रदः सुधामयः पुरस्वामी भक्तानामस्तदायकः मुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाश किरणो जगदानन्दकारणः निस्सपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भौम्यो भुवनप्रतिपालकः सकलाप्तिहरः सौम्यजनकः साधु सर्वागमज्ञः सर्वज्ञो सनकादिमुनिस्तुतः शितच्छस्त्रध्वजोपेतः सीताङ्गः सीतभूषणः श्वेतमाल्याम्बरधरश्वेतगन्धानुलेपुरः दशाश्वरथसम्रूपभो दण्डपाणिधनुद्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रगोऽत्यन्तविनयप्रियदायकः करुनारस सम्पूर्णः अर्पटप्रभुरं ययः चतुरश्वासनारूढश्चतुरोदिन्यवाहनः विवस्वन्मण्डलाग्नेयवासो वसुसमुद्धितः दा महेश्वरप्रियो दान्तो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजोद्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावासबुदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनगरो प्रलाशसमिधप्रियः एवम् नक्षत्रनाथस्य नाम्नामष्टोत्तरम् शतम् इति श्रीचन्द्राष्टोत्तरशशनामस्तोत्रम्